ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् గాయత్రి జపం చేసేటప్పుడు చెయ్య ఇట్లా పెట్టి ఈ కణుపులు 1 2 3 4 5 6 7 8 9 10 ఈ విధంగా లెక్కించాలి. ప్రాతకాలంలో చేసేటప్పుడు నాభి దగ్గర చెయ్యి బోర్లించి వేళ్ళని దగ్గరగా ఉంచి చేయాలి. మధ్యాహ్న కాలంలో హృదయం దగ్గర ఉంచి చెయ్యి బోర్లించి జపం చేయాలి. సాయంకాలంలో ఓష్ఠవుల దగ్గర అనగా పెదవుల దగ్గర చెయ్యి ఉంచి చెయ్య బోర్లించి జపం చేయాలి. తత్సత్ బ్రహ్మార్పణం అస్తు మిత్రస్య చరుషణే ధృతః శ్రవో దేవస్య సానసిం సత్యం చిత్రశ్రవః తమం మిత్రోజనానో యాతయతి ప్రజానన్ మిత్రోదాధార పృథివీం ఉతద్యాం మిత్రః కృష్టీః అనిమిషాభిచష్టే సత్యాయ హవ్యం ఘృతవద్విధేమ ప్రసమిత్ర మర్తో అస్తు ప్రయస్వాన్ యస్త ఆదిత్య శిక్షతి వ్రతేన నహన్యతే నజీయతే త్వోతో నైనం అగుంహో అశ్నోతి అంతితో న దూరాత్ ఆసత్యేన రజసా వర్తమానో నివేశయన్ అమృతం మర్త్యం చ హిరణ్యయేన సవితారథేన దేవో యాతి భువనా విపశ్యన్ ఉద్వయం తమసస్పరి పశ్యంతో జ్యోతిరుత్తరం దేవం దేవత్ర సూర్యమగన్మ జ్యోతిరుత్తమం ఉదుత్యం జాతవేదసం దేవం వహంతి కేతవః దృశే విశ్వాయ సూర్యం చిత్రం దేవానాం ఉదగాదనీకం చక్షుర్మిత్రస్య వరుణస్యాగ్నేః ఆప్రాద్యా వా పృథివీ అంతరిక్షగం సూర్య ఆత్మా జగతః తస్థుషశ్చ తచ్చక్షుః దేవహితం పురస్తాత్ శుక్రముచ్చరతు పశ్యేమ
जीव्येम शरदशतम् शरदशतम् जीवेम जीवेम शरदशतम् शरदशतम् नन्दाम नन्दाम शरदशतम् शरदशतम् मोदाम मोदाम शरदशतम् शरदशतम् भवाम भवाम शरदशतम् शरदशतम् शृणवाम शृणवाम शरदशतम् शरदशतम् प्रब्रवाम प्रब्रवाम शरदशतम् शरदशतम् अजीतास्याम अजितास्याम शरदशतम् शरदशतम् ज्योक्ष सूर्यम् दृशे योक्ष सूर्यम् दृशे य उदगात् य उदगात् महतोर्नवात् महतोर्नवात् विभ्राजमानः विभ्राजमानः शरीरस्य मध्यात् शरीरस्य मध्यात् समावृषभः समावृषभः लोहिताक्षः लोहिताक्षः सूर्यो विपश्चिन् सूर्यो विपश्चिन् मनसा पुनातु मनसा पुनातु इमं मे वरुण इमं मे वरुण श्रुधेहवम् श्रुधेहवम् अद्या च मृडय अद्या च मृडय त्वामवस्युराचके वामवस्युराचके तत्त्वायामि तत्त्वायामि ब्रह्मणा ब्रह्मणा वन्दमानः वन्दमानः तदाशास्ते तदाशास्ते यजमानः यजमानः हविर्भिः हविर्भिः अहेडमानः अहेडमानः वरुणेह वरुणेह बोध्युरुषगुंस बोध्युरुषगुंस मान आयुः मान आयुः प्रमोषीः प्रमोषीः यच्चिद्धिते यच्चिद्धिते विशो यथा विशो यथा प्रदेव वरुणव्रतम् प्रदेव वरुणव्रतम् नीमसि नेमसे द्यविद्यवि यविद्यवि यत्किञ्चेदम् यत्किञ्चेदम् वरुणदैव्ये वरुणदेव्ये जनेभिद्रोहम् जनेभिद्रोहम् मनुष्याः मनुष्याः चरामसि चरामसि अचित्ति अचित्ति यत्तव यत्तव धर्मयुयोऽपिम धर्मायुयोऽपिम मानस्तस्मा मानस्तस्मा देनसो देवरीरिषः येन सो देवरीरिषः कितवासो इदवासो यद्रिरिपुः यद्रिरिपुः न दीवी न दीवि यद्वाघा सत्यम् यद्वाघा सत्यम् उतयन्न विद्म उदयन्न विद्म सर्वाता विश्य सर्वाताविश्य शिथिरेव शिथिरेव देवाथा ते स्याम देवाथा ते स्याम वरुणप्रियासः वरुणप्रियासः ॐ नमः ॐ नमः प्राच्यै दिशे प्राच्यै दिशे याश्च देवता याश्च देवता एतस्याम् एतस्याम् प्रतिवसन्ति प्रतिवसन्ति एताभ्यश्च नमः एताभ्यश्च नमः नमो दक्षिणायै नमो दक्षिणायै दिशे दिशे याश्च देवता याश्च देवता एतस्याम् एतस्याम् प्रतिवसन्ति प्रतिवसन्ति एताभ्यश्च नमः एताभ्यश्च नमः नमः प्रतीच्यै नमः प्रतीच्यै दिशे दिशे याश्च देवता याश्च देवता एतस्याम् एतस्याम् प्रतिवसन्ति प्रतिवसन्ति एताभ्यश्च नमः एताभ्यश्च नमः नम उदीच्यै
उदीच्यै नम उदीच्यै दिशे दिशे याश्च देवता याश्च देवता एतस्याम् एतस्याम् प्रतिवसन्ति प्रतिवसन्ति एताभ्यश्च नमः एताभ्यश्च नमः नम ऊर्ध्वायै नम ऊर्ध्वायै दिशे दिशे याश्च देवता याश्च देवता एतस्याम् एतस्याम् प्रतिवसन्ति प्रतिवसन्ति एताभ्यश्च नमः एताभ्यश्च नमः नमोधरायै नमोधरायै दिशे दिशे याश्च देवता याश्च देवता एतस्याम् एतस्याम् प्रतिवसन्ति प्रतिवसन्ति एताभ्यश्च नमः एताभ्यश्च नमः नमो वान्तरायै नमो वान्तरायै दिशे दिशे याश्च देवता याश्च देवता एतस्याम् एतस्याम् प्रतिवसन्ति प्रतिवसन्ति एताभ्यश्च नमः एताभ्यश्च नमः नमो गङ्गा यमुनयोः नमो गङ्गायमुनयोः मध्ये ये वसन्ति मध्ये ये वसन्ति ते मे प्रसन्नात्मानः ते मे प्रसन्नात्मानः चिरञ्जीवितम् चिरञ्जीवितम् वर्धयन्ति वर्धयन्ति नमो गङ्गा